कलयुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः अग्निराज्यस्कविद्यते गृहपतिर्युवा हव्यवाज्युक्वास्यः पुरस्त्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणा वसुनेथ यज्ञे कृतेनत्वन्तनवा वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पूर्णातर्विपरापतु सुपूर्णा पुनरापदा वस्नेव विक्रीणावः इषमोर्जगोंशतक्रतो सप्तमे अग्ने समिधः सप्तजिह्वाः सप्तऋषयः सप्तधामप्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयानि प्रणस्वा घृतेन स्वाहा माता महाराज्ञी जय। सोमवराते गतोदितः जपेदः स्वनः परुषदति दुर्गाणि विश्वानावे वसन्धन्तरितात्यग्निः कामज्ञवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टान् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि चरसे नमः। नमः पार्वतीपतये हर हर महादेव हर। ओम मेधारा सतशिवा एषा हूयते धनुष्यवायेन मेषाधारामस्मिन् लोके बिन्दवानोपतिष्ठतास्येन जुहोतिते योगाज्यं तेजो वसोद्धारा तेजसैवास्मै तेजो वरुन्धे कामा वै वसोद्धारा कामावरुन्धे सदोषसा उमावर्धन्दुवाङ्गिरः यमुनेर्वाजेभिरागतम् राज्ञी सम्राज्ञी स्वराज्ञी अर्चिशोचिः तपोहलोभाः अग्निस्वोमो बृहस्पतिः विश्वे देवा भुवनस्य गोपाः ते सर्वे सङ्गत्या इदं मे प्रावतावचः पदकृस्यामपतयोरयीनां भूर्भुवस्वः स्वाहा। सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। मुहूर्तस्सु मुहूर्तो अस्तु।